इपिजी पाठशाला कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम्। डॉक्टर शत्रुघ्न पाणिग्राही नाम्नाहम् अधुना श्री सोमनाथ संस्कृत विश्वविद्यालये स्नातकोत्तर वेद विभागे तत्र कार्यं करोमि। अपि च वेद वेदांग संकायस्य अध्यक्षोऽस्मि। इदानीं पितृसूक्तस्य पाठं पठामः। अत्र आदौ वेदः भवति यज्ञप्रधानः। तत्र यज्ञसम्पादनार्थमेव वेदस्य आविर्भावः। तत्र सृष्टेः मूलकारणं भवति एव अयमेव वेदः। अयमेव वेदः द्विधा विभज्यते, कर्मकाण्डे ज्ञानकाण्डे इति भेदेन। यदि वयं पश्यामः तर्हि यज्ञकर्मणि चत्वारः ऋत्विजः भवन्ति। तेषु ऋग्वेदस्य होता नामक ऋत्विक् सः देवानाम् आवाहनं करोति। अर्थात होता नाम आह्वाता, आवाहनकर्ता। अपरः अध्वर्यु नाम ऋत्विक्, सः देवानां कृते अग्नौ हविप्रदानं करोति। अतः तस्य नाम अध्वर्यु। अध्वरं नाम यज्ञः। अध्वरं युनक्ति इति अध्वर्युः, अर्थात अध्वरस्य नेता, यज्ञस्य नेता। सः यजुर्वेदस्य पाठं करोति। सामवेदस्य ऋत्विक् उद्गाता, ऊर्ध्वं गायति इति उद्गाता। सः सामवेदस्य मंत्रोपरि गानं करोति, ऋचापरि गानं करोति। अन्ततः गत्वा अथर्ववेदस्य यः ऋत्विक् ब्रह्मा, जाते जाते विद्या वदति ब्रह्मा जातविदः, अर्थात चतुर्षु वेदेषु यस्य ज्ञानमस्ति स एव ब्रह्मा। मनसः मार्गं संस्करोति स एव ब्रह्मा। यज्ञस्य निरीक्षणं कार्यं करोति। अत्र कर्मकाण्डे देवानां प्राधान्यं वर्तते, ज्ञानकाण्डे ब्रह्मणः प्राधान्यं वर्तते। कर्मकाण्डे देवाः स्तूयन्ते, ज्ञानकाण्डे ब्रह्मणः स्तुतिर्भवति। तत्र यदि वयं पश्यामः तत्र शुक्लयजुर्वेदस्य प्रथम अध्यायतः आरभ्य ऊनचत्वारिंशत् अध्यायं यावत् यज्ञो वै श्रेष्ठतमः कर्म। अन्ततः गत्वा कथयति ज्ञानमपि अपेक्षते, अर्थात ज्ञानकर्मणयोः समुच्चय भावः अपेक्षते। अत्र प्रश्नः आगच्छति, यदि कर्मणा मुक्तिर्नास्ति, कर्मणः संपादनेन को लाभः? अंधं तमः प्रविशन्ति ये अविद्यामुपासते ततो भूय इवते तमो यौ ये विद्यया रताः। अर्थात कर्मणापि मुक्तिर्नास्ति, ज्ञानेनापि मुक्तिर्नास्ति। अर्थात ज्ञानेन साकं कर्मणा साकं ज्ञानमपि अपेक्षते। अत्र यज्ञकर्मणि प्रायशः जमकं देवम् उद्दिश्य एव तत्र यागः भवति, हवि प्रदीयते। परन्तु पितृदेव सकाशात् अपि
यज्ञसम्पादनं भवति। किमर्थम् इत्युक्ते पितरः अपि देवाः, अतः तेषां सकाशात् अपि हवि प्रदीयते, हविप्रदानं भवति। कथं पितरः देवाः इति? देवशब्दस्य निर्वचने भवति देवोदानादवा द्विपानादवा द्योतनादवा द्युस्थानो वा भवति। सः देवः जः द्युस्थाने भवति, अपरेभ्यः किञ्चित् ददाति। अनेन न्यायेन पितृपुरुषाः ये उपरि तिष्ठन्ति, पुत्रलोके तिष्ठन्ति, अन्तरिक्षलोके तिष्ठन्ति, तेऽपि अस्माकं जीवपुरुषाणां कृते सर्वविधं सुखं प्रयच्छन्ति। अतः तेऽपि पितरः यज्ञार्हाः भवन्ति। यज्ञेषु तेषां महत्त्वपूर्णं स्थानं विद्यते। अतः अनेन स्पष्टं भवति, तत्र वैदिकवाङ्मयस्य अनुशीलनेन ज्ञायते पितृमेधयागः इति नाम्ना एकः यागः अस्ति, येन यागस्य सम्पादनेन यजमानः स्वकीय पितृपुरुषं प्रति श्रद्धाञ्जलिं वा आदरभावं प्रकटयति। इदानीन्तनसमाजेपि जनाः गृहे गृहे श्राद्धकर्म आचरन्ति, पिण्डपितृयागमपि कुर्वन्ति, तर्पणकार्यमपि सम्पादयन्ति। अतः पितृपुरुषाः अपि देवसदृशाः, देवरूपाः सन्ति। तेषां कृते ऋग्वेदे यजुर्वेदे प्रायशः अधिकाधिकमन्त्राः अपि दृश्यन्ते। अत्र ऋग्वेदस्य दशमण्डलान्तर्गत 14-15 सूक्तस्य पितृसूक्तस्य अध्ययनं वयं कुर्मः। अत्र शुक्लयजुर्वेदस्य अनुशीलनेन ज्ञायते यत् देवतावत् अपि पितृपुरुषाणां सकाशात्, पितृदेवानां सकाशात् अपि फलप्रदानं भवति। तदा देवानां कृते आहुति भवति चेत् तर्हि स्वाहाकारेण एव भवति, वषट्कारेण वा भवति। परन्तु पितृदेवानां सकाशात् यदि आहुति प्रदीयते चेत् स्वधाकारेण भवति। किमर्थम् इत्युक्ते स्वधा वै पितॄणाम् अन्नम् इति श्रुतिवचनात् ज्ञायते। स्वधायिभ्यः, स्वधां नाम अन्नं प्रति पितरः गच्छन्ति इति। तेषु लोकेषु पितृलोकानां स्थानं सर्वोपरि वर्तते, स्थानं स्वतन्त्रं वर्तते। त्रिषु लोकेषु पितृलोकानां स्थानं स्वतन्त्रं वर्तते। अत्र पितृलोकम् इति कथ्यते। अस्य लोकस्य देवः यमः, अर्थात् यमदेवः पितृलोकस्य राजा अस्ति। पितरः तत्र यमस्य शासने स्थित्वा सुखेन तिष्ठन्ति। यदा कदा यजमानः आवाहनं करोति तत्र यज्ञकर्मणि यज्ञमण्डपम् आगत्य स्वकीय हविभागमपि ग्रहणं कुर्वन्ति। ऋग्वेदे दशममण्डले सूक्तद्वये एव तत्र पितृस्तुतिपरकमन्त्राः प्रतिपादिताः सन्ति। तत्र वैदिकमन्त्रानुसारं पितरः त्रिविधाः सन्ति, उत्तम मध्यम अधम भेदात्। यथाविधं श्रौतकर्मानुष्ठाय पितृत्वं प्राप्ताः उत्तमाः, स्मार्तकर्ममात्रपराः मध्यमाः, अत्रापि केचित् संस्कारैः विफलाः असंस्कृताः अधमाः। पुनः तत्रापि भेदः दृश्यते। केचन पितरः सन्ति अर्वाचीनः, केचन प्राचीनः। प्राचीन अर्वाचीन भेदेन तत्र भेदोपि दृश्यते। अग्निदेवः पितृपुरुषाणां विषये सर्वं जानाति, अतः अग्निदेवः अत्र होतारूपः अग्निरूपदेवः अस्माकं यज्ञस्थले आगच्छति।
पितृभिः सह आगच्छति। यतोहि अग्निदेवः भवति देवानां दूतरूपः, सः आवाहनं करोति। अत्रैव अग्निदेवः अपि पितृभिः सह आगत्य यज्ञस्थले आगच्छति, यज्ञं प्रति आगच्छति। अर्थात् यथा पितरः यज्ञे आगत्य हविद्रव्यं प्राप्नुयात् तद्वत् कार्यम् अग्निदेवः करोति, तद् कार्यम् अग्निदेवः सम्पादयति। अत्र पितरः बहुविधाः सन्ति। केचन पितरः बर्हिषदपितरः सन्ति, केचन अग्निस्योत्तपितरः सन्ति, केचन पितरः ये सोमपानरताः सन्ति, केचन पितरः ये अग्निदग्धाः सन्ति, अनग्निदग्धाः सन्ति। एते सर्वविधाः ये पितरः सन्ति, तेषां सर्वेषां पितृपुरुषाणां कृते यजमानः प्रार्थयति, कथयति, हे पितरः, त्वम् अस्माकं कृते अस्माकं यज्ञे आगत्य अस्माकं प्रदत्तं हवि भक्षय। अत्र पितृसूक्तस्य प्रथम मन्त्रः उदिरतामबर उत्परास उन्मध्यमाः पितर सौम्यासः असुंज इयूरभृका ऋतज्ञास्ते नो अवन्तु पितरो हवेषु। पदपाठः उत ईरताम् अवरे उत पराशः उत मध्यमाः पितरः सौम्यासः अशुं ये इयुः अवकाः ऋतज्ञाः ते नः अवन्तु पितरः हवेषु। अन्वयः ये अवरे पितरः ते उदिरता, जे पराशः उत मध्यमः उत सौम्यासः ते उदिरता, जे अवृकाः ऋतज्ञाः अशुं इयुः ते पितरः हवेषु नः अवन्तु। पदार्थः अवरे पितरः अर्थात अधमः पितरः ते पितरः उदिरताम् अर्थात अभ्युन्नति लभ्यताम् उत्तमं हवि प्राप्नुवन्तु इति। जे पराशः जे उत्तमप्रकृतिकाः पितरः उत एवं च मध्यमाः स्मार्तकर्मकारिणः पितरः तेपि उदिरताम् हविर्लभ्यन्ताम्। सौम्यासः सोमसम्पादिनः सोमप्रियाश्च जे पितरः जे अभृकाः भृकवत् अरण्यस्वद्वत् अस्मासु हिंसाम् अकुर्वन्तः सौम्याः पितरः। ऋतज्ञाः ऋतं नाम सत्यं यज्ञं वा जानाति इति ऋतज्ञाः जे पितरः पूर्वमेव यज्ञं सम्पादितवन्तः तादृशाः जे पितरः आशुं प्राणान् इयुः पालयितुं ते पितरः ते सर्वेपि विशिष्टाः पितृलोकवास्तव्याः जे पितरः हवेषु आह्वानेषु नः अस्मान् सर्वान् यजमानान् अवन्तु नाम रक्षन्तु। व्याख्या त्रिविधः पितरः उत्तमा मध्यमा अधमाश्चेति इति भेदेन। यथाविधं श्रौतकर्मानुष्ठाय पितृत्वं प्राप्ताः उत्तमाः, स्मार्तकर्ममात्रपराः मध्यमाः, अत्रापि केचित् संस्कारैः विफलाः असंस्कृताः अधमाः। इमे सर्वेपि पितरः भृकवत् हिंसां न कुर्वन्तः अस्मत् अनुष्ठिते यज्ञे वा यज्ञं जानन्तः अस्मत् प्राणं रक्षितुं प्राप्ताः ते पितरः अस्मदीयेषु आह्वानेषु अस्मान् रक्षन्तु। द्वितीय मंत्रः इदं पितृभ्यो नमो अस्त्वद्यये पूर्वासो ज परा उपराश इयुः ये पार्थिवे रजस्या निषत्ता ये वा नूनं शुभ्रजनासु वीक्षु। पदपाठः इदं पितृभ्यः नमः अद्य ये पूर्वाशः उपराशः इयुः ये पार्थिवे रजसि आ निषत्ताः ये वा नूनं शुभ्रजनासु वीक्षु। अन्वयः पूर्वाशः ये इयुः उपराशः ये पार्थिवे रजसि आ निषत्ताः ये वा शुभ्रजनासु वीक्षु नूनम् अद्य इदं नमः अस्तु। पदार्थः पूर्वाशः जजमानोत्पत्तेः पूर्वम् उत्पन्नाः ज्येष्ठ भातृपिता महोदयाः ये इयुः जे पितृलोकम् उपगताः पितरः। उपराश जे अर्थात जे खलु यजमान जन्मोत्तरकाले समुत्पन्नाः
अर्थात अल्पायुषः अल्पायुष कारणात् एव मृताः कनिष्ठ भातृ स्वपुत्रादयः वा इयुः पितृलोकं प्राप्ताः। जे पार्थिवे रजसी जे अपि अन्ये पृथ्वी संबंधिनः रजगुण प्रधानाः संसार प्रियः पितरः संसार प्रियाः पितरः जे सन्ति ता आ निशात्ताः श्राद्धादि स्वीकाराय आगत्य उपविष्टाः सुवृजनासु सुसमृद्धासु पितृकर्म संपादने समृद्धाः समर्थाः धनवन्तः ये जनाः तेषु अथवा धन समृद्धा साध्रादि कर्मपरासु वीक्षु प्रजासु स्थिताः पितरः तेभ्यः नूनम् अस्मिन् काले अद्य अस्मिन् पितृकर्मानुष्ठान दिवसे इदं प्रस्तुतम् उच्चार्यमाणो नमः नमस्कारः अस्तु अर्थात् भवन्तु। अत्र यतोहि नमस्कारेण पितृदेवाः तृप्यन्ते। अत्र व्याख्या यजमानस्य जे पूर्वजाः पितृलोकं प्राप्ताः यजमान जन्मानन्तरम् उत्पन्नाः पितृलोकं प्राप्ताः जे कनिष्ठ भातृस्वपुत्रादयः पितरः जे च अन्येपि पार्थिवलोके यह पितृकर्मणि स्वभागग्रहणाय उपस्थिताः जे पितरः तथा जे वा केचित् इमे बन्धुवर्गरूपाः पितरः धनसमृद्ध्या श्राद्धादि कर्मपरासु बन्धुरूपासु प्रजासु आगत्य उपविष्टाः तेभ्यः सर्वेभ्यः पितृभ्यः इदं नमः अस्तु अयम् आहुति प्रदान पूर्वकं नमस्कारो भवतु। मंत्रः अहं पितॄन् सुविदत्रान् आवीक्षि नपातं च विक्रमणं च विष्णोः वर्हिषदोजे स्वधया सुतस्य भ्रजन्त पित्वस्त इहागमिष्ठाः। पदपाठः आ अहं पितॄन् सुविदत्रान् अवीक्षि नपातं च विक्रमणं च विष्णोः वर्हिषदः ये स्वधया सुतस्य भजन्त पित्वः ते इह आगमिष्ठाः। अन्वयः अहं सुविदत्रान् पितॄन् आ अवीक्षि विष्णोः नपातं च विक्रमणं च वर्हिषदते इह आगमिष्ठाः स्वधया सुतस्य पित्वः भजन्ते। पदार्थः अहं यजमानः सुविदत्रान् भक्तिं सम्यक्तया जानन्तः पितॄन् आ अवीक्षि आभिमुख्येन प्राप्तवान् अस्मि विष्णोः व्यापनशीलस्य यज्ञस्य यतोहि विष्णुर्वै यज्ञः इति कथ्यते नपातम् अविनश्वरत्वं च विक्रमणं विशेषणक्रमणं विशेषप्रवृत्तिमिति सायणः वर्हिषदः ते सर्वे कुशोपविष्टाः पितरः देवा वा इह अस्मिन् कर्मणि आगमिष्ठाः आगताः प्राप्ता वा स्वधया पुरोडासन्नेन पिण्डानेन वा सह सुतस्य अभिसुतस्य सोमस्य पितुः अन्नस्य भागं भजन्ते नाम सेवन्ते। व्याख्या अहं मदीयां भक्तिं सम्यक्तया अवगच्छतः पितॄन् लब्धवान् अस्मि विष्णोः अविस्वरत्वं विशेषेण प्रवृत्तिं च लब्धवान् अस्मि। जे पितरः कुशेषु उपविशन्ति ते आदरपूर्वकं समागत्य अभिसुतस्य सोमस्य भागं सेवन्ते। अत्र चतुर्थमन्त्रः वर्हिषदः पितरा उत्त्यर्वागीमावो हव्या चक्रुमाजुषध्वं त आगतावशा सन्तमेनाथा नः संयोररोपो दधात। पदपाठः वर्हिषदः पितरः उति अर्वाक् इमा वह हव्या चक्रुम जुषध्वं ते आ गत अवशा शम तमेन अथ नः शम योः अरपः दधात। पदार्थः हे वर्हिषदः पितरः हे यज्ञोपस्थिताः यज्ञे उपविष्टाः पितरः अर्वाक अर्वाचीनानाम् अस्माकं रक्षणं भवद्विधेया इति भावः। वह युष्मदर्थं हव्यः एतानि हविंसि चक्रुमहे वयं यजमानः अतएव यूयं सर्वे वर्हिषद पितरः एतानि हविंसि जुषध्वं नाम सेवध्वं ते हविर्जुष्टवन्तो यूयं सन्तमेन सुखतमेन अवसारक्षणेन तव आगत अस्माकं समक्षम् आगच्छत यज्ञस्थले वा आगच्छत। अथ तदनन्तरम् अत्र आगमनानन्तरं नः अस्मभ्यं
सम नाम सुखम, जोह दुःख वियोगम, अरपः पापरहितम, निष्पापम वा दधात नाम दत्त। व्याख्या। हे बर्हिषद पितरः अर्वाचीनानाम् अस्माकं यजमानानां रक्षा भवद्भिः कार्या। जुष्मदर्थं मया निष्पादितानि एतानि हविंसि यूयं सेवध्वम्। तादृशेः हविजुष्टवन्तो यूयं पितरः सुखतमेन रक्षणेन युक्तः सन्तः अस्माकं यज्ञे आगत्य अस्मान् सर्वान् यजमानान् दुःखवियुक्तेन सुखेन पुण्येन वा युक्तान् कुरुत इति। पंचममन्त्रः। उपहूता पितरः सौम्यासो बर्हिषेषु निधिषु प्रियेषु ता आगमन्तु त इह श्रुवन्त्वधि ब्रुवन्तु ते त्वन्त्वस्मान्। पदपाठः। उपहूताः पितरः सौम्यासः बर्हिषेषु निधिषु प्रियेषु ते आगमन्तु ते इह श्रुवन्तु अधि ब्रुवन्तु ते अवन्तु अस्मान्। पदार्थः। सौम्यासः सोमसम्पादिनः पितरः पितृजनाः बर्हिषेषु यज्ञार्हेषु प्रियेषु रुचिप्रदेषु तृप्तिकरेषु वा निधिषु नाम हवनीय द्रव्यरूपेषु धनेषु निधि सदृशेषु हविषु निमित्तभूतेषु सत्सु उपहूताः अस्माभिः आहूताः ते पितरः इह अस्मिन् पितृकर्मणि यज्ञकर्मणि वा आगमन्तु नाम आगच्छन्तु। ते पितरः शृण्वन्तु शृण्वन्तु अस्माकं प्रार्थना स्तुतिर्वा कामनावशिष्टं स्तवनं वा शृण्वन्तु। अधिब्रुवन्तु श्रुत्वा च साधुरयं यजमान इति आदरेण कथयन्तु। ते तादृशाः पितरः अस्मान् अवन्तु नाम अस्मान् सर्वान् रक्षन्तु पालयन्तु च। व्याख्या। अनुग्रहपरायणाः सोमरसपानप्रियाः पितरः यज्ञार्हेषु तृप्तिदायकेषु हविषु अस्माभिः आहूताः। ते सर्वे पितरः यज्ञवेद्याम् आगच्छन्तु अस्माकं स्तोत्राणि शृण्वन्तु यजमानोऽयं प्रशंसनीयः इति कथयन्तु तथा अस्मान् सर्वान् मनुष्यान् पालयन्तु। तत्र निष्कर्षरूपेण वक्तुं शक्यते आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारं केशवं प्रति गच्छति इति कथनेन ज्ञायते यथा जलधाराः बहुविधा नद्याः तत्र अन्ततो गत्वा सागरे एव निमज्जन्ति तथैव सर्वविधान् नमस्कारान् प्रार्थनाश्च स्तुतिश्च अन्ततो गत्वा यमदेवेव प्राप्नोति। किमर्थम् इत्युक्ते तत्र यज्ञकर्मणि देवः भवति एव विष्णुः सः यज्ञपुरुषः इति कथ्यते अतः यज्ञो वै विष्णुः कथ्यते। अत्रापि सः रक्षति रक्षणं करोति पालनं करोति तथैव यमदेवः अपि पितृपुरुषाणां पालनं करोति रक्षणं करोति। यथा पुराणेषु श्रूयते अस्य जगतः पालनकर्ता विष्णुः तथैव वैदिकशास्त्रेपि यमसूक्ते श्रूयते यत् अस्माकं पितृपुरुषाणां पालकः यमः इति अस्माकं जीवपुरुषाणां पथप्रदर्शकः यमः इति। अतः यथा विष्णुदेवः स्तूयते तथैव यमोपि स्तूयते। अत्र यमदेवः अस्माकं मार्गस्य रक्षणं करोति अस्माकं कृते पथप्रदर्शकः अस्ति अस्माकं नीतिनिर्धारणं करोति अस्माकं कृते नैतिकविचारान् प्रयच्छति। अतः अयं देवः जीवैः अस्माभिः स्तोतव्यः प्रार्थनीयश्च। यागः इति नाम्ना एकः यागः अस्ति येन यागस्य सम्पादनेन यजमानः स्वकीय पितृपुरुषं प्रति श्रद्धाञ्जलिं वा आदरभावं प्रकटयति। इदानीन्तनसमाजेपि जनाः गृहे गृहे
श्राद्धकर्म आचरन्ति, पिण्डपितृयागमपि कुर्वन्ति, तर्पणकार्यमपि सम्पादयन्ति। अतः पितृपुरुषाः अपि देवसदृशाः, देवरूपाः सन्ति। नमो नमः।